पुरुषायुषु जीवन्यो निरातंका निरीतयः यन्मदीयाः प्रजास्तस्य हेतुस्त्वद् ब्रह्मवर्चसम् पुरुषायुषु जीवन्यः तथायुः पुरुषः इति वेदेषु पुरुषायुषं नाम शतायुषम् इत्यर्थः शतवर्षजीविन्यः तस्य प्रजाः आसन् पुरुषायुषु जीविन्यः निरातंकाः निर्भयाः इत्यर्थः निरीतयः they were also free from all natural calamities इत्यर्थः निरीतयः निरातंकाः यन्मदीयाः यत् मदीयाः प्रजाः यदि मम प्रजाः निरीतयः निरातंकाः पुरुषायुषु जीविन्यः सन्ति तस्य कारणं तस्य हेतुः कारणं त्वद्ब्रह्मवर्चसं तव ब्रह्मवर्चसमेव ब्रह्म अनुष्ठान अध्ययनादि कर्मणा आसादितं वर्चः ब्रह्मवर्चसम् इति कथ्यते आयुः जीवितकालः पुरुषस्य आयुः पुरुषायुषं वर्षशतमित्यर्थः शतायुर्वै पुरुषः इति श्रुतेः अचतुर विचतुर सुचतुर इति दीर्घसूत्रमस्ति तत्र सर्वेषामपि अच् प्रत्ययः भवति समासान्तप्रत्ययः इत्यादि सूत्रेण अच् प्रत्ययान्तो निपातः निपात्यन्ते एते सर्वे मदीयाः प्रजाः पुरुषायुषं जीवन्ति इति पुरुषायुषु जीवन्यः निरातंकाः निर्भयाः आतंको भयम् आशंका इति हलायुधः आतंकः नाम तस्य अर्थः भयं नाम फियर आशंका नाम रिस्क और डेंजर आशंका नाम रिस्क और डेंजर इति हलायुधः निरीतयः ईतिः नाम some kind of natural calamity निरीतयः नाम free from natural calamities निरीतयः इति अत्र लिस्ट दीयते निरीतयः अतिवृष्ट्यादिरहिताः इति यत् तस्य सर्वस्य तद्ब्रह्मवर्चसं तव व्रताध्ययन संपत्तिः एव हेतुः व्रतानुष्ठानानि अध्ययनं च स्वाध्यायं ब्रह्मयज्ञं ऋषिभिः ब्रह्मयज्ञं कर्तव्यः भवति प्रतिदिनं ब्रह्मयज्ञो नाम अधीतस्य स्वाध्यायः इत्यर्थः व्रत अध्ययन संपत्तिरेव திருப்பி சொல்லிகிட்டே இருக்கணும் அத்தியனம் பண்ணது ஏன்னா மறந்து போகும் அதுக்காக அது டெய்லி அதுக்கு அதை வந்து ஆச்சமனம் பண்ணி சங்கல்பம் பண்ணி அதுக்கு உண்டான இதெல்லாம் ரிஷிகள்லாம் தியானம் பண்ணிவிட்டு மந்திர திரஷ்டாக்கள் இருக்காங்க அவ தியானம் பண்ணிவிட்டு அந்த மந்திரங்கள்லாம் திருப்பி அத்தியனமான மந்திரங்கள்லாம் டெய்லி சொல்லிகிட்டே இருக்கும் அதுதான் பிரம்மயஜ்ஞம் व्रताध्ययन संपत्तिरेव हेतुः व्रताध्ययन संपत्तिः इत्येतद् ब्रह्मवर्चसम् इति हलायुधः ब्रह्मणः वर्चः ब्रह्मवर्चसं ब्रह्महस्तिभ्यां वर्चसः इत्यच् प्रत्ययः अतिवृष्टिः अनावृष्टिः मूषिकाः शलभाः शुकाः अत्यासन्नाश्च राजानः षडेताः ईतयः स्मृताः अत्र लिस्ट् ईति नाम आवली दत्ता ईति नाम वेरी ग्रेट कलामिटी अतिवृष्टि कलामिटी अनावृष्टि कलामिटी मूषिकाः rabies plague everything comes शलभाः नाम these crickets what they do is सस्यानि विनाशयन्ति सस्यानि नष्टानि भवन्ति शलभैः सुकाः अपि तादृशमेव அத்தியாசன்னாஸ்த ராஜானா எப்போது ராஜா கிட்ட ரொம்ப நெருங்கி இருக்கக்கூடாது பெரிய பதவியில் இருக்கிறவங்ககிட்ட நெருங்கி இருக்கக்கூடாது திடீர்னு மேல பாய்வா ஏதாவது ப்ராப்ளம் உண்டு அத்தியாசன்னாஸ்த ராஜானா வெரி நியர் இத்தியர்த்தः षडेताः ईतयः स्मृताः बिग कैलामिटी षडेताः ईतयः स्मृताः इति कामन्तकः दिस इज फ्रॉम कामन्तकः ग्रन्थः राजनीतिग्रन्थः अस्तु पुरुषायुषु जीविन्यः निरातंका निरीतयः यन्मदीयाः प्रजास्तत्र हेतुस्त्वद्ब्रह्मवर्चसं वर्षशतायुष्काः यदुक्तं शतायुर्वै पुरुषः इति व्याध्या आदि उपद्रवरहिताः
निरातङ्काः नाम व्याध्यादि उपद्रवरहिताः अतिवृष्टिरणावृष्टिर्मूषकाः शलभाः सुखाः अत्यासन्नाश्च राजानः षडेता ईतयः स्मृताः इति षडीति वर्जिताः यदेवं विधाः मदीयाः प्रजाः तत्र कारणं त्वदीयं तपस्वाध्यायानुष्ठानसम्भृतं तेजः तपः स्वाध्याय अनुष्ठानं स्वाध्याय प्रवचने एवे इति नाको मौद्गल्यः इति श्रुतिवचनं स्वाध्याय प्रवचनम् एव तपः इति श्रुतिवचनमस्ति तद्धि तपः तद्धि तपः इति श्रुतिवचनमस्ति पुरुषायुषु जीवन्यो निरातङ्का निरीतयः यन्मदीयाः प्रजास्तस्य हेतुस्तद्ब्रह्मवर्चसम्